Radhe Krishna. Om Shri Gurubhyo Namaha. Sriman Narayaneeyam Dashakam number 95. Dhyana Yogam. Tune Sandra. आदौ हैरण्यगर्भीं तनुमविकल जीवात्मिकामास्थितस्त्वं जीवत्वं प्राप्य माया गुणगणकचितो वर्तसे विश्वयोनि। तत्रोद्वृद्धेन सत्त्वेन तु गुणयुगलं भक्तिभावं गतेन चित्वा सत्त्वं च हित्वा पुनरनुपहितो वर्तिता हे त्वमेव। सत्त्वोन्मेषाद् कदाचित् खलु विषयरसे दोषबोधेऽपि भूमन् भूयोऽप्येषु प्रवृत्तिः सतमसि रजसि प्रोतते दुर्निवारा। चित्तं तावद्गुणाश्च ग्रथितमिगमितस्तानि सर्वाणि रोद्धुं तुर्ये त्वय्येकभक्तिः श्रवणमिति भवान् हंसरूपी न्यगादीत्। सन्ति श्रेयांसि भूयान् यपि रुचिभिदया कर्मिणां निर्मितानि क्षुद्रानन्दाश्च शान्ता बहुविधगतयः कृष्णतेभ्यो भवेयुः। त्वं चाचक्यातशक्ये ननु महिततमां श्रेयसां भक्तिमेकां त्वद्भक्त्यानन्दतुल्यः खलु विजयजुषां सम्मतः केन वा स्यात्। त्वद्भक्त्या तुष्टबुद्धेः सुखमिह चरतो विच्युताशस्य चाशाः सर्वास्युः सौख्यमय्य सलिलगुहरहस्येव तोयैकमय्यः। सोऽयं खल्विन्द्रलोकं कमलजभवनं योगसिद्धिश्च हृद्याः नाकाङ्क्षत्येतदास्तां स्वयमनुपतिते मोक्षसौख्येऽप्यनीहः। त्वद्भक्तो बाध्यमानोऽपि च विषयरसैरिन्द्रियाशान्तिहेतोः भक्त्यैवाक्रम्यमानैः पुनरपि खलु तैर्दुर्बलैर्नाभिजय्यः। सप्तार्चिर्दीपितार्चिर्दहति किल यथा भूरिदारुप्रपञ्चं त्वद्भक्त्योगे तथैव प्रदहति दुरितं दुर्मदह्वेन्द्रियाणां। चित्तार्द्रीभावमुच्चैः वपुषि च पुलकं हर्षबाष्पं च हित्वा चित्तं शुध्येत् कथं वा किमु बहु तपसा विद्यया वीतभक्तेः। त्वद्गाता स्वादसिद्धाञ्चन सततमरीं रुज्यमानोऽयमात्मा चक्षुर्वत्तत्त्वसूक्ष्मं भजति न तु तदापि अस्तया तर्ककोट्या। ध्यानं ते शीलयेयं समतनुसुखबद्धासनो नासिकाग्र न्यस्ताक्षः पूरकात्यैर्जितभवनपतश्चित्तपद्मं त्ववाञ्छम्। ऊर्ध्वाग्रं भावयित्वा रविविदुषिकिनः संविचिन्त्योपरिष्टात् तत्रस्तं भावये त्वां सजलजलधर श्यामलं कोमलाङ्गम्। आनीलश्लक्ष्णकेशं ज्वलितमकरसत्कुण्डलं मन्दहास स्यन्दार्द्रं कौस्तुभश्रीपरिगदवनमालोर्हाराभिरामं श्रीवत्साङ्गं सुबाहुं मृदुलसतुदरं काञ्चनच्छायचेलं चारुस्निग्धोरुमम्बोरुहललितपदं भावयेऽहं भवन्तम्। सर्वाङ्गेष्वङ्गरङ्ग कुतुकमिति मुहुर्धारयन्नीश चित्तं तत्राप्येकत्र युञ्जे वदनसरसिजे सुन्दरे मन्दहासे। तत्रालीनं तु चेतः परमसुखचिद्यद्वैतरूपे वितन्वत्। अन्यन्नो चिन्तयेयं मुहुरिति समुभारूढयोगो भवेयम्। इत्थं त्वध्यानयोगे सति पुनरणिमाद्यष्टसंसिद्धयस्ताः दूरशुद्ध्यादयोऽपि ह्यहमहमिकयां सम्पतेयुर्मुरारे। त्वत्सम्प्राप्तौ विलम्बावहमखिलमिदं नात्रिये कामयेऽहं त्वामेवानन्दपूर्णं पवनपुरपते पाहि मां सर्वतापात्। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। सर्वत्र गोविन्दनाम सङ्कीर्तनं। गोविन्द गोविन्द। राधे कृष्ण।